श्रीभवानी स्तवन् नमामि त्वरितां देवी सुन्दरां सुभगां सुखां नानारूपधरामद्यां सर्वप्राणिते रतां षट्चक्रपुत्रनिलयां सहस्रारालयां परां नागरूपां कुण्डलिनीम् अम्बादेवीं नमाम्यहं सोऽहं मन्त्रमयीं धीरा जपरूपिणीं सर्वबीजमयीं शक्तिम् अम्बादेवीं नमाम्यहं हें बीजां वाग्भवां वाणीं वाग्गोचरमण्डलां वाचस्पतिनुतां शक्तिम् अम्बादेवीं नमाम्यहं क्लीं कामबीजचलनां चातुर्वर्ण्यकृतालयां कामे कल्पितकन्दर्पाम् अम्बादेवीं नमाम्यहं सर्वसिद्धिजननीं सकलागमसेवितां सामीप्यदायिनीं शक्तिम् अम्बादेवीं नमाम्यहं नवाक्षरपरां शान्तां षोडशाक्षरमीरितां द्विपञ्चाशन्मातृरूपाम् अम्बादेवीं नमाम्यहं कल्पतितां विष्णुमायां बिन्दुत्रयकृतालयां षट्कोणकोणमध्यस्थाम् अम्बादेवीं नमाम्यहं वर्तुलां भैरवयुताम् अष्टवर्णेश्च युग्मकां शूलवर्गाष्टकयुताम् अम्बादेवीं नमाम्यहं चक्रराजमयीं मन्त्रं सर्वचक्राणि सेवितां वेदाक्षरनुतां नीलाम् अम्बादेवीं नमाम्यहं सप्तस्वैरीरगीयमानां मूर्च्छाग्रामे निसेवितां तालनाट्यकृताह्लादाम् अम्बादेवीं नमाम्यहं रजोरूपमयीं कालीं कालनिद्राप्रवर्तका विष्णुनेत्रास्य निलयाम् अम्बादेवीं नमाम्यहं